वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे अस्मिन् इदमस्ति षष्ठं सत्रम्। पूर्वतनसत्रे वयं नियतलिङ्गानां शब्दानां विषये किञ्चित् चिन्तनं कुर्वन्तः आस्म। केचन शब्दाः भवन्ति विशेष्य निघ्नाः। विशेष्यस्य यत् लिङ्गमस्ति तद् अनुसरन्ति ते शब्दाः। तो नियतलिङ्गाः ये शब्दाः सन्ति तेषां कस्यामपि स्थितौ लिङ्गपरिवर्तनं न भवति। ते शब्दाः नियतलिङ्गाः। यथा एकम् उदाहरणं दर्शितमासीत्, रमेशः मम मित्रम्। रमेशः इति पुल्लिङ्गशब्दः प्रयुक्तः अस्ति इति कारणतः मित्रः इति वक्तव्यं नास्ति। किमर्थमिति चेत् मित्रशब्दस्य लिङ्गं नियतं सुहृत् इत्यर्थे, नपुंसके एव। रमेशः मम मित्रम् इत्येव वक्तव्यम् इति प्रथमम् उदाहरणं दर्शितम् आसीत्। इदानीं ततः अग्रे शुद्धिकौमुदी पुस्तके 21तमं पृष्ठम् अस्ति। अग्रे अग्रिमः शब्दः अस्ति वाहनम्। मयूरः षण्मुखस्य वाहनम्। मूषकः गणेशस्य वाहनम्। अत्र मयूरः वा मूषकः वा पुल्लिङ्गशब्दः अस्ति। तस्मात् कारणात् वाहनः इति प्रयोगः कृतः नास्ति। किमर्थमिति चेत् वाहनशब्दस्य लिङ्गं नियतं सर्वदा नपुंसकलिङ्गे एव भवति। अतः मयूरः षण्मुखस्य वाहनम्, मूषकः गणेशस्य वाहनम्। व्यावहारिकम् उदाहरणम् अन्यदपि वक्तव्यं चेत् द्विचक्रिका मम वाहनम्। त्रिचक्रिका कस्यचित् कार्यकर्तुः वाहनम्। एवं प्रयोगः करणीयः। 22तमे पृष्ठे आरम्भे एवं लिखितमस्ति, वाहनशब्दः अपि नियतलिङ्गः। अतः मयूरमूषकौ पुंसिस्तः चेदपि वाहनशब्दः नपुंसके एव। वाहनविषये कोशः यथा सर्वं स्यात् वाहनं यानम् इति अमरकोशः, तत्र नपुंसकलिङ्गमेव सूचितमस्ति। अतः तथैव प्रयोगः करणीयः। अग्रिमः शब्दः अस्ति व्यक्तिः। वाक्यं दर्शितमस्ति, रामो नाम कश्चन व्यक्तिः एवम् उक्तवती। वाक्ये दोषः अस्ति। वाक्यं तु दर्शितमस्ति, रामो नाम कश्चन व्यक्तिः एवम् उक्तवती। अत्र रामः पुमान्, व्यक्तिः तु स्त्रियाम्। अतः तद्विशेषणं स्त्रियां स्यात्। तस्मात् कश्चन व्यक्तिः इति न काचन व्यक्तिः इति प्रयोक्तव्यम्। व्यक्तिः स्त्रियाम् इत्यतः क्रियापदस्थानीयं भूतकृदन्तरूपं स्त्रियाम् उक्तवती इति अस्ति। पूर्वतनवाक्ये रामो नाम कश्चन व्यक्तिः एवम् उक्तवती इति वाक्ये उक्तवती इति प्रयोगः कृतः अस्ति। न उक्तवती इति पदं मह्यं न रोचते इति यदि कश्चित् चिन्तयति, उक्तवती इति पदं यदि न रोचते तर्हि लिङ्गभेदरहितं
अवदत् इति लङ् रूपं प्रयुज्यतां नाम। भूतकृदन्तस्य तथैव साक्षात् लकार रूपस्य च प्रयोगे अयमेव भेदः। लङ् लकार रूपस्य प्रयोगः क्रियते चेत् लिङ्गं न ज्ञायते। रामः अपि अगच्छत्, सीता अपि अगच्छत्, मित्रमपि अगच्छत्, किन्तु तवतु प्रत्ययान्तस्य प्रयोगं कुर्मः चेत् रामः गतवान्, सीता गतवती, वाहनं गतवत्, एवं प्रयोगः करणीयः भवति। अतः यदि न रोचते तर्हि साक्षात् लकार रूपमेव प्रयुज्यताम्। व्यक्तिभेदेन अभिधेयः तु पुरुषः एव अस्मिन् वाक्ये। तथापि व्यक्तिः स्त्रियामेव नियतलिङ्गत्वात्। अभिधेयः जनः पुरुषः, तथापि व्यक्तिशब्दः स्त्रीलिङ्गे अस्ति। एतदत्र स्मर्तव्यं यत् अभिधेयः अर्थः अन्यलिङ्गकः चेदपि अभिधायकं पदम् अन्यलिङ्गकं भवितुम् अर्हति संस्कृतभाषायाम्। एतद् संस्कृतस्य वैशिष्ट्यम् अस्ति। तस्मात् कारणात् रामो नाम काचन व्यक्तिः अवदत्। रामः पुरुषः चेदपि काचन व्यक्तिः इति प्रयोगः करणीयः। अग्रिमः शब्दः अस्ति बन्दिः, बन्दी। कारागारे यः जनः बद्धः भवति सः बन्दी इति कथ्यते अथवा बन्दिः इति कथ्यते। वाक्यं दर्शितमस्ति बन्द्या कारागारात् पलायितम्। इदं शुद्धम्। अत्र बन्दी शब्दः बन्दिः इति वा स्त्रीलिङ्गे। अतः बन्दिः चेदपि बन्दी चेदपि तृतीया विभक्ति एकवचन रूपं तु बन्द्या इत्येव भवति। अतः बन्द्या कारागारात् पलायितम्। यद्यपि पलायितः जनः कश्चन पुरुषः, तथापि तन्निर्देशाय प्रयुक्तः बन्दी इति शब्दः स्त्रियामेव। पुनः किञ्चित् स्मृतमिति कारणतः वक्तुम् इच्छामि। यद्यपि महाराजादीनां वन्दनं यः करोति, स्तवनं यः करोति, सोऽपि कथ्यते वन्दी शब्देन। वन्दिमागधाः इत्यादयः शब्दाः सन्ति। वन्दी एव बन्दी अपि स्यात् उभयोरभेदात्। केषुचित् कोशेषु एवम् अर्थः न दृश्यते, बन्दी शब्दः न दृश्यते, वन्दी शब्दः दृश्यते। उभयोरभेदात् सः एव एषः शब्दः इति चिन्तयितुं शक्यते। अन्यदपि किञ्चित् स्मारयितुम् इच्छामि। यदि कश्चन पुरुषः एव बद्धः अस्ति, तद्विषये विशेषतया वक्तुम् इच्छामि इति चेत् कदाचित् बन्धी इत्यपि प्रयोक्तुं शक्नुयाम। तदा तु बन्धः अस्य अस्ति इति बन्धी इति शब्दः इति कल्पयित्वा कारागारे बन्धिनः सन्ति, बन्धी पलायनं कृतवान् इत्यपि वक्तुं शक्नुयाम। एषा अन्या गतिः। अनन्तरमस्ति पुस्तके व्याध्यादयः केचन शब्दाः। अन्ये केचन सामान्याः शब्दाः सन्ति। येषां च लिङ्गविषये वयं प्रमादं कुर्मः। अस्मादृशानां बहूनां सम्भाषणे एषः प्रमादः भवति। अतः ग्रन्थकारेण तादृशानां संग्रहः अत्र कृतः अस्ति। ते केचन प्रयोगाः यथा सः,
व्याध्या ग्रस्तः अस्ति। वृत्तस्य परिधिः कात्र सन्धिः न कृता, तेन काचन ध्वनिः श्रुता, जनैः सेतुः निर्मिता। ये भाषां कदाचित् सम्यक् जानन्ति दोषपूर्णानि एव वाक्यानि उच्यमानानि सन्ति खलु इति आश्चर्यं प्रकाशयेयुः। बुद्ध्या एतादृशानि वाक्यानि सन्ति, किन्तु शुद्धं न एतत्। एतेषु वाक्येषु प्रयुक्ताः व्याधि परिधि संधि ध्वनि सेतवः स्त्रीलिंग भ्रमं जनयन्ति। तस्मात् कारणात् वाक्येषु दोषः दृश्यते। अतः एव एतेषु वाक्येषु तेषां स्त्रीत्वं प्रयुक्तम् अस्ति, किन्तु ते सर्वे शब्दाः पुंसि एव। तस्मात् एतानि सर्वाणि वाक्यानि अशुद्धानि। तर्हि शुद्धानि वाक्यानि कथं भवेयुः इति चेत् सः व्याधिना ग्रस्तः अस्ति। वृत्तस्य परिधिः कः इति न ज्ञातम्। अत्र सन्धिः न कृतः, तेन कश्चन ध्वनिः श्रुतः, जनैः सेतुः निर्मितः। एवं शुद्धरूपाणां प्रयोगः अस्माभिः करणीयः। एवं एते शब्दाः साधवः। एतेषां विषये कोशप्रामाण्यं दर्शयति ग्रन्थकारः। व्याधिविषये अस्ति स्त्रीरुग्रुजा चोपताप रोग व्याधि गदामयाः इति अमरकोशः। तत्र ऋक् रुजा इति शब्दद्वयमपि स्त्रीलिङ्गमस्ति, किन्तु अनन्तरम् उपतापः, रोगः, व्याधिः, गदः, आमयः एते सर्वेपि शब्दाः पुल्लिङ्गाः सन्ति। अस्माभिः तथैव प्रयोगः करणीयः। परिधि शब्द विषये कोशः अस्ति परिवेशस्तु परिधिः, अमरकोशः। संधि शब्द विषये संधिर्ना, अमरकोशः। ध्वनि विषये शब्दे निनाद निनद ध्वनि ध्वान रवस्वनाः एते सर्वेपि शब्दाः पुल्लिंग शब्दाः सन्ति अमरकोशे। सेतु विषये अस्ति सेतुरालौ स्त्रियां पुमान्, ये अमरकोशः। सेतुः पुमान् इत्यर्थः। अतः एते पंच शब्दाः विशेषतया भ्रमजनकाः सन्ति। व्यवहारे तेषां प्रयोग विषये अस्माभिः जागरूकता ऊढव्या। एवं नियतलिङ्गानां केषाञ्चित् शब्दानां विषये कथनम् अभवत्। अन्ये केचन शब्दाः सन्ति ये च उभयलिङ्गाः सन्ति। लिङ्गद्वये तेषां प्रयोगः युज्यते, साधुः अपि सः। कथम् इति चेत् कोशे लिङ्गानुशासनादिषु उभयलिङ्गता बहुधा उच्यते एव। ते सर्वे अत्र न दर्श्यन्ते, तेषां सर्वेषाम् अत्र दर्शनं न कृतं ग्रन्थगौरवभयात्। केचन उभयलिङ्गकाः व्यावहारिकाः शब्दाः अत्र दर्श्यन्ते। यथा तेन स्वकुटुम्बं कष्टेन पोष्यते स्म। कुटुम्ब शब्दः पुंसि नपुंसके च इति वदति कोशः। अतः उभयतापि प्रयोगः साधुः। कश्चन यदि स्वेन स्वकुटुम्बः कष्टेन पोष्यते इति प्रयोगः क्रियते चेत् सः प्रयोगः अपि साधुः एव। कुटुम्बम् इति वा कथयतु,
कुटुम्बः इति वा कथयतु। उभयथापि शुद्धमेव। गृहिण्या विविधाः शाकाः क्रीताः। शाकशब्दः पुंसि नपुंसके च, अतः शाकः क्रीतः शाकं क्रीतम् इति उभयथा अपि प्रयोगः साधुः। कोशप्रामाण्यं यथा अस्त्री शाकं हरितकम् इति। अस्त्री नाम स्त्रीलिङ्गे नास्ति, पुल्लिङ्गे भवितुमर्हति, नपुंसकलिङ्गे भवितुमर्हति। शाकः वा शाकं वा। अतः वयं मया आपणं गत्वा शाकाः क्रेतव्याः इति वक्तुं शक्नुयाम, अथवा मया शाकानि क्रेतव्यानि इति वा वक्तुं वयं शक्नुयाम। अग्रिमं वाक्यमस्ति, सः अर्गलाम् अपसार्य द्वारस्य कवाटम् उद्घाटितवान्। द्वारस्य कवाटद्वयं भवति, तयोः योजनार्थं काचित् लघ्वी पट्टिका भवति, सा कथ्यते अर्गला इति कथ्यते। अतः सः अर्गलाम् अपसार्य द्वारस्य कवाटम् उद्घाटितवान्। अस्मिन् वाक्ये अर्गला इति स्त्रियां प्रयुक्तः अस्ति सः शब्दः। सः नपुंसके अपि भवितुम् अर्हति। अतः यदि सः अर्गलम् अपसार्य कवाटम् उद्घाटितवान् इति वदति तदपि शुद्धमेव। अर्गला इति वा अर्गलम् इति वा। तथा हि कोशः तद्विष्कम्भोर्गलं न इति अमरकः, अमरकोशः। अग्रिमः शब्दः अस्ति चषकः। वाक्यमस्ति, सः चषकः उत्तमः अस्ति। चषकशब्दः पुंसि नपुंसके च, तथा हि कोशः चषकोस्त्री पानपात्रम् इति अमरकोशः। वयं विशिष्य सम्भाषणशिबिरेषु चषकशब्दं पुल्लिङ्गत्वेन एव अधिकतया प्रयुञ्ज्महे। यदि कश्चन अहं अत्र चषकम् अस्ति इति वदति चेत् दोषः इति न वक्तव्यम् अस्माभिः। किमर्थमिति चेत् चषकः इत्यपि अस्ति, चषकम् इत्यपि अस्ति, शुद्धमेव रूपम्। अग्रे, एषः सभामण्डपः अतिविशालः अस्ति। सभामण्डपः अतिविशालः अस्ति। मंडप शब्दः पुंसि नपुंसके च, कोशो यथा मंडपोस्त्री जनाश्रयः इति। तस्मात् कारणात् मंडप शब्दः नपुंसके अस्ति। यद्यपि अत्र पुंसि प्रयोगः दर्शितः अस्ति, वयम् एतदेव वाक्यम् एतद् सभामण्डपम् अतिविशालम् अस्ति इत्यपि वक्तुं शक्नुमः। एतद्विषये कोशः यथा मण्डपोस्त्रे जनाश्रयः इदानीमेव उक्तम् अमरकोशः अस्ति। अनन्तरमस्ति तेन नगरगमनाय शकटः आरूढः। शकटशब्दः पुंसि नपुंसके च, अतः शकटः आरूढः शकटम् आरूढम् एतद्द्वयमपि भवितुमर्हति। मार्गे शकटः अस्ति शकटम् अस्ति इति वक्तुं शक्नुमः उभयतापि। तथा हि कोशः क्लीबेन शकटोस्त्री स्यात् इति अमरः। तत्र अनः इत्येकः शब्दः अस्ति, जानन्ति एव।
बहवः कदाचित् न जानीयुः केचन। स च शब्दः सकारान्तशब्दः। अनः, अनसि, अनांसि इति रूपाणि भवन्ति तस्मिन्नेव अर्थे। तो शकटशब्दः पुल्लिङ्गेऽपि अस्ति, नपुंसकलिङ्गेऽपि अस्ति। न अनः इति शब्दस्तु नपुंसके एव, क्लीबे अनः। शकटः तु अस्त्री, नाम स्त्रीलिङ्गे नास्ति, नपुंसकलिङ्गेऽपि अस्ति, पुल्लिङ्गेऽपि अस्ति इति। अग्रिमः शब्दः अस्ति वृक्षे पक्षिभिः नीडः रचितः। नीड शब्दः पुंसि अपि अस्ति, नपुंसके अपि अस्ति। अतः पक्षिभिः वृक्षे नीडं रचितम् इति प्रयोगः अपि साधुः एव। तथा हि कोशः कुलायो नीडमस्त्रियाम् इति अमरकोशः। किन्तु कुलाय शब्दः पुल्लिङ्गशब्दः एव, नीड शब्दः तु लिङ्गद्वयेपि अस्ति। कुलायो नीडमस्त्रियाम्। अग्रिमं वाक्यमस्ति एषः तडागः कमलैः शोभते। तडाग शब्दः पुंसि नपुंसके च। कोशप्रामाण्यं यथा पद्माकरस्तडागोस्त्री इति अमरः। तस्मात् कारणात् एतद् तडागं कमलैः शोभते इति वाक्यमपि साधु एव। अपघातकारणतः तस्य पादे व्रणः जातः। एषः व्रणशब्दोऽपि पुंसि नपुंसके च। अतः अपघातकारणतः तस्य पादे व्रणं जातम् इति प्रयोगः अपि शुद्धः एव। लिङ्गद्वये अस्ति इत्यत्र कोशप्रामाण्यमस्ति। व्रणोस्त्रियाम् ईर्ममरुः क्लीबे इति अन्येपि शब्दाः सन्ति, किन्तु एषः शब्दः व्रणशब्दः पुल्लिङ्गेऽपि अस्ति, नपुंसकलिङ्गेऽपि अस्ति। नदीतीरे क्रीडता बालकेन पङ्कः स्पृष्टः। पङ्कशब्दः पुंसि नपुंसके च। कोशो यथा अस्त्री पङ्कं पुमान् पाप्मा इति। अतः एतद् वाक्यं नदीतीरे क्रीडता बालकेन पङ्कं स्पृष्टम् इत्यपि भवितुमर्हति। सः प्रयोगः अपि शुद्धः एव। मुनिना कमण्डलुः स्पृष्टः। कमण्डलु शब्दः पुंसि नपुंसके च। अतः मुनिना कमण्डलु स्पृष्टम् इत्यपि वाक्यं भवितुमर्हति। तथा हि कोशः कमण्डलुः स्यात् करके न स्त्री न प्लक्षपादपे इति मेदिनी कोशः दर्शितः अस्ति। कमण्डलु शब्दोऽपि लिङ्गद्वये अस्ति। एतावदुक्त्वा अनन्तरं शुद्धिकौमुदीकारः लिखति अत्र अन्ये अपि केचन उभयलिङ्गकाः व्यावहारिकाः शब्दाः दर्शिताः सन्ति। सर्वेषाम् उदाहरणं दर्शितं नास्ति, केवलं सः रूपद्वयं दर्शयति, प्रामाण्यं दर्शयति। यथा पार्श्वः पार्श्वम्, पार्श्वमस्त्री इति अमरकोशः। कण्टकः कण्टकं, कण्टको न स्त्रिया इति मेदिनी कोशः। अतः वयं मार्गे कण्टकाः सन्ति, तो मार्गे कण्टकानि सन्ति उभयतापि प्रयोक्तुं शक्नुमः। मोदकः मोदकं, मोदकः खाद्यभेदे अस्त्री इति मेदिनी कोशः। अतः वयम् अद्य प्रातःकाले
अल्पाहारार्थं मोदकाः सन्ति इति वा मोदकानि सन्ति इति वा वयं वक्तुं शक्नुमः। मोदकः इति वा मोदकम् इति वा उभयतापि प्रयोगः कर्तुं शक्यते। मण्डः मण्डम् मण्डोस्त्री सारपिच्छयोः क्षीरस्य उपरि भागे पिच्छिलः यः भागः भवति स मण्डशब्देन कथ्यते। न केवलं क्षीरे अन्यत्रापि सः शब्दः मण्डः भवितुमर्हति मण्डं वा भवितुमर्हति। मण्डः मण्डम्। तिलकं तिलकः ललाटे यद् ध्रियते तत् तिलकम् अथवा तिलकः। तमालपत्रतिलक चित्रकाणि विशेषकं द्वितीयं चतुरीयं च न स्त्रिया इति अमरः दर्शितः अस्ति। अत्र विशिष्य तिलकशब्दः यः अस्ति सः पुल्लिङ्गशब्दः वा नपुंसकलिङ्गशब्दः वा अथवा अतः तस्मात् कारणात् तस्याः ललाटे तिलकम् अस्ति इति वा तिलकः अस्ति इति वा प्रयोगः कर्तुं शक्यते। तिलकः तिलकं वा। अग्रिमः शब्दः अस्ति किरीटं किरीटः उभयतापि। किरीटं पुन्नपुंसकम् इति अमरः। अतः श्रीकृष्णस्य ललाटे अथवा शिरसि किरीटम् अस्ति अथवा किरीटः अस्ति इति वक्तुं शक्नुमः। फलकः फलकं फलकोस्त्री इति अमरः। अस्माकं कक्ष्यासु पाठनसमये फलकस्य उपयोगं वयं कुर्मः एव। अतः फलकं तु तत्र दृश्यते एव। फलकं दृश्येत फलकः वा दृश्येत रूपद्वयमपि शुद्धमस्ति। स्मारयितुम् इच्छामि सामान्यतः अस्माकं काचित् धारणा अस्ति वस्तूनि भवन्ति चेत् तेषां नाम यदि लिङ्गद्वयेपि अस्ति वयं सामान्यतः नपुंसकलिङ्गस्य एव प्रयोगं कुर्मः। तेन छात्राणाम् अधिकः भ्रमः न भवति इति तावदेव। कृष्णफलकम् इति नपुंसकलिङ्गमेव सामान्यतः वयं प्रयुञ्ज्महे। कश्चन कृष्णफलकः इति वदति चेत् न दोषः। सः केचन शब्दाः लिङ्गद्वये भवितुमर्हन्ति। अतः लिङ्गद्वये ये शब्दाः सन्ति तत्र वस्तुविषये वयं नपुंसकलिङ्गशब्दस्य प्रयोगं कुर्याम चेत् उत्तमम् इति कश्चन आशयः। पीठः पीठं विष्टरः पीठमस्त्रियाम् इति त्रिकाण्डकोशः। पीठम् उपवेशनस्थानमिदस्ति। विष्टरः इति शब्दः अस्ति सिंहविष्टरः। सः शब्दः पुल्लिङ्गशब्दः। किन्तु पीठम् इत्यस्ति नपुंसकलिङ्गशब्दः अस्ति पुल्लिङ्गशब्दोऽपि अस्ति। पीठः पीठं वा। सौधः सौधं भवनम् इत्यर्थे। यच्च भवनं सुधया लिप्तं भवति तदनन्तरं सौधं भवति सौधः वा भवति। सौधोस्त्री राजसदनम् इति अमरः। अतः एषः सौधः सुन्दरः अस्ति अथवा एतत् सौधं सुन्दरम् अस्ति उभयतापि प्रयोगः कर्तुं शक्यः। खलीनः खलीनं कविका तु खलीनोस्त्री इति अमरः। खलीनं नाम अश्वस्य नासा रज्जुः भवति खलीन शब्देन उच्यते। तद् खलीनः वा खलीनं वा उभयतापि। पुच्छः पुच्छं शुनकस्य पुच्छः दीर्घः अस्ति अथवा शुनकस्य पुच्छं दीर्घम् अस्ति उभयतापि। पुच्छोस्त्री
लोमलाङ्गूले इति अमरकोशः। ततः अग्रे अस्ति तारका तारकं, नक्षत्रे चाक्षिमध्ये च तारकं तारकापि च इति शाश्वतः कोशः। अत्र शुद्धिकौमुदीकारः भिन्न भिन्न कोशेभ्यः प्रामाण्यं संगृह्य संगृह्य लिखितवान् अस्ति। प्रामाण्यं तु अस्ति सर्वेषां। तारका इत्यपि तारकम् इत्यपि अस्ति। वलयः वलयम्, वलयः कंठरोगे न कंकणे पुंनपुंसकम्। विशिष्य वयम् आभरण विशेषः इत्यर्थे एतस्य प्रयोगं कुर्मः। हस्ते यत् आभरणं ध्रियते तस्य वलयः इति कथनम् अथवा वलयम् इति वा कथनम्। लिङ्गद्वयेपि प्रयोक्तुं शक्यते। अग्रे अस्ति शूर्पः शूर्पम्, धान्यादीनां शोधनार्थं यद् उपयुज्यते तद् शूर्पः अथवा शूर्पम्। प्रस्फोटनं शूर्पमस्त्रे इति अमरकोशः। लिङ्गद्वये प्रयोगः अस्ति शूर्पः इति वा शूर्पम् इति वा। अंगारः अंगारम्, अथनस्त्रे स्यादंगारः इति अमरकोशः। अतः वयं चुल्याम् अंगाराः सन्ति इति वा चुल्याम् अंगाराणि सन्ति इति वा प्रयोक्तुं शक्नुमः। अनन्तरं गोमयः गोमयम् उभयतापि अस्ति। गोमयः अस्ति गोमयम् अस्ति। स्वच्छतां कर्तुं गोमयः लाभाय भवति अथवा गोमयं लाभाय भवति इति प्रयोगः कर्तुं शक्यः। गोविट् गोमयमस्त्रियाम् इति अमरकोशस्य प्रामाण्यमस्ति। अतः गोमयः अस्ति गोमयम् अस्ति, उभयतः अपि प्रयोगः भवितुमर्हति। अनन्तरमस्ति नूपुरः नूपुरम्। शिशोः पादे नूपुरः अस्ति अथवा नूपुरम् अस्ति। नूपुरः नूपुरम्। पादाङ्गदं तु तुलाकोटिर्मञ्जरी मञ्जीरो नूपुरोस्त्रियाम्। मञ्जीर शब्दोऽपि अस्ति, नूपुर शब्दोऽपि अस्ति। अस्त्रियाम्। अतः नूपुरः इत्यपि नूपुरम् इत्यपि। अनन्तरमस्ति लोहः लोहम्। लोहोस्त्रे शस्त्रके इति मेदिनी कोशः। अयः अस्ति। अयः इति तु कश्चन लोहः अथवा अयः इति किञ्चन लोहम्, उभयतः अपि वक्तुं शक्नुमः। ताम्रमपि लोहः वा लोहं वा। मणिशब्दः अस्ति। मणिः पुल्लिङ्गे स्त्रीलिङ्गे च अस्ति। उभयत्रापि रूपं समानं, मणिः इत्येव दृश्यते। मणिः मणिमणयः, पुल्लिङ्गे स्त्रीलिङ्गेपि मणिः मणिमणयः। प्रथमा विभक्तौ रूपे भेदः न भवति। विशिष्य तृतीया विभक्तौ मणिना भूषितः सर्पः किमसौ न भयङ्करः इति वाक्यमस्ति। तत्र मणिशब्दः पुल्लिङ्गे प्रयुक्तः अस्ति। मण्या इत्यपि तृतीया एकवचनं प्रयोक्तुं शक्यते यदि मणिशब्दः स्त्रीलिङ्गत्वेन गृह्यते। अतः मणिः स्त्रीपुंसयोः अश्मजातौ इति मेदिनी। मणिशाणोल्लीढः समरविजयी हेति दलितः इति एकवलयानन्दे प्रयोगः अस्ति। तत्र तु पुल्लिङ्गे प्रयोगः अस्ति, शाणोल्लीढः मणिः। उभयतापि तस्य प्रयोगः कर्तुं शक्यते। मणिः पुल्लिङ्गे मणिः स्त्रीलिङ्गे उभयतापि।
अनन्तरमस्ति क्रकचः क्रकचम्। काष्ठस्य वृक्षस्य वा छेदनार्थम् उपयुज्यमानं दीर्घं साधनं क्रकचः इत्युच्यते। क्रकचः वा क्रकचं वा। क्रकचः करपत्रे स्त्रे इति पुनः मेदिनीकोशः। अतः कर्मकराः न कर्मकराणां निकटे क्रकचः अस्ति अथवा क्रकचम् अस्ति, उभयतापि प्रयोक्तुं शक्नुमः। तदनन्तरं कञ्चन विषयं शुद्धिकौमुदीकारः आरभते। वृक्षः पुंसि फलं नपुंसके इति आरम्भः अस्ति। वाक्यद्वयं दर्शितमस्ति। गृहिण्या 10 आम्राः क्रीताः, कृषिकेण 10 आम्राः आरोपिताः। वाक्यद्वयं दर्शितमस्ति। अनन्तरं सः लिखति, अत्र वाक्यद्वयेपि आम्रशब्दः पुंसि प्रयुक्तः अस्ति। गृहिण्या 10 आम्राः क्रीताः, कृषिकेण 10 आम्राः आरोपिताः इति। प्रथमे वाक्ये सः फलवाचकः। गृहिण्या 10 आम्राः क्रीताः। किं वक्तुम् इच्छति इति चेत् सा 10 आम्रफलानि क्रीतवती इति वक्तुम् इच्छति। तत्र फलम् अभिप्रेतमस्ति। द्वितीये च वाक्ये वृक्षवाचकः अस्ति आम्रशब्दः। कृषिकेण आम्राः आरोपिताः नाम आम्रवृक्षाः आरोपिताः इत्यर्थः। फलवाचके पुल्लिङ्गप्रयोगः दोषाय। गृहिण्या आम्रफलानि क्रीतानि इत्यर्थे गृहिण्या आम्राः क्रीताः इति प्रयोगः क्रियते चेत् दोषः भवति। अतः प्रथमं वाक्यम् अशुद्धम्। एकः एव शब्दः संस्कृतभाषायां फलं वृक्षं च वदति, यथा आम्रशब्दः। अतः तया किं वक्तव्यमासीत् इति चेत् गृहिण्या 10 आम्राणि क्रीतानि। फलम् इति अभिप्रायः मनसि अस्ति चेत् नपुंसकलिङ्गस्य एव प्रयोगः करणीयः। वृक्षः इति अर्थः अभिप्रेतः चेत् पुल्लिङ्गशब्दस्य एव प्रयोगः करणीयः। तो संस्कृते बहवः शब्दाः फलमपि वदन्ति वृक्षमपि वदन्ति, तादृशाः शब्दाः सन्ति। किन्तु वृक्षवाचकत्वे तस्य पुल्लिङ्गता, फलवाचकत्वे च नपुंसकलिङ्गता। अतः एव आम्रवृक्षः इति वक्तव्यं नास्ति, आम्रवृक्षः इति वक्तव्यं नास्ति। आम्रः इति एतावता एव अलम्। मम गृहस्य पुरतः आम्रवृक्षः अस्ति इति वक्तव्यं नास्ति। स्पष्टप्रतिपत्तये अहं वदामि, भ्रमः मा भवतु इति कृत्वा वदामि इति वदति चेत् अङ्गीकुर्मः। किन्तु आवश्यकता नास्ति। मम गृहे आम्रः अस्ति इति वदामि चेत् तस्य अर्थः आम्रवृक्षः इत्येव। एवमेव आम्रफलम् इति वक्तव्यं नास्ति। आम्रम् इत्येतावता एव अलम्। कण्डोले 10 आम्रफलानि सन्ति तथा कथनस्य आवश्यकता नास्ति। कण्डोले 10 आम्राणि सन्ति इति कथनमपि पर्याप्तं भवति। पुनः वदामि, स्पष्टप्रतिपत्तये वृक्षशब्दं वा फलशब्दं वा अहं प्रयुञ्जे इति कश्चन वदति चेत् वयं न निवारयामः। वदतु, आम्रवृक्षः इति वदतु, आम्रफलम् इति वा वदतु, किन्तु समानः शब्दः वृक्षमपि वदति फलं वदति। यदा वृक्षं वदति तदा सः पुल्लिङ्गशब्दः, यदा फलं वदति तदा नपुंसकलिङ्गशब्दः। अथवा पुल्लिङ्गशब्दः वृक्षं वदति, नपुंसकलिङ्गशब्दः फलं वदति इति अर्थम् अवगच्छामः। फले लुकु इति सूत्रेण
विकारावयव विकारावयव प्रत्ययस्य मयटः विकारावयव इत्यर्थे अत्र मयट प्रत्यय अस्ति प्रत्ययस्य फले लुक् भवति तर्हि नपुंसकत्वं कथमागतम् इति चेत् आम्रम् इति लोकात् नपुंसकता च अतः आम्रः इत्युक्ते आम्रवृक्षः आम्रम् इत्युच्यते चेत् आम्रफलम् एवमेव अन्यानि कानिचित् रूपाणि दर्शितानि सन्ति केवलं पठामः पनसः इत्युक्ते पनसवृक्षः पनसम् इति वदामि चेत् पनसफलम् आमलकः वृक्षः आमलकं फलम् जम्बीरः वृक्षः जम्बीरं फलम् नारिकेलः वृक्षः नारिकेलं फलम् प्रसंगवशात् वदामि नारिकेलः इव नालिकेरः इत्यपि शब्दः अस्ति नारिकेलः नालिकेरः उभयतापि नारिकेलः वृक्षः नारिकेलं फलम् नारंगः वृक्षः नारंगं फलम् दाडिमः वृक्षः दाडिमं फलम् खर्जूरः इति वदामि चेत् खर्जूरवृक्षः खर्जूरम् इति वदामि चेत् खर्जूरफलम् वृन्ताकः वृन्ताकम् वृन्ताकः इति वृक्षः वृक्षः वा वृक्षकः वा लघुः भवति सः स्यात् वृक्षकः अनन्तरं वृन्ताकम् इति फलम् किन्तु सर्वे फलवाचकाः नपुंसके एव इति न नियमः फलवाचकाः सर्वेपि शब्दाः नपुंसकलिङ्गे एव भवन्ति इति भ्रमः न करणीयः किमर्थमिति चेत् द्राक्षा भल्लातकी एला इत्यादयः शब्दाः सन्ति फलम् इति अर्थमेव द्योतयन्ति किन्तु ते शब्दाः स्त्रीलिङ्गे सन्ति कलायः अस्ति सः शब्दः कलायः पुंसि एवं इतरत्रापि ऊह्यम् अतः किञ्चित् जागरूकतया अस्माभिः ऊहा अपि करणीया एतावता अद्यतनपाठं समापयामि नमो नमः।